श्रीगणेशाय नमः। अथ श्री संकटमोचन हनुमान अष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणां। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युताम्। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणां। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युताम्। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं
हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां
किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात्। तुष्टाव भक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात्। तुष्टाव भक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः।
श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य
तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना
यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति
विमोचनमहाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचनमहाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणां धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचनमहाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो
लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्।
श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां। यया जीवितवानाद्य तां शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। श्रीहनुमद्देवार्पणमस्तु। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं।
धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्यूयं मम हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतां यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्र एतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् श्रीहनुमद्देवार्पणमस्तु।